असौ गुणमयैर्भावे भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मिते सुनिर्मिष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावन लीलावतारानुरतो देवतीर्यन्नरादिशो जय जय श्रीमद्भागवते महापुराणे पारमहंस्यायां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने द्वितीयोऽस्रवारे नमः श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव प्रत्येक अध्यायमा एउटा बत्ती बालेर घुमाउनु भयो भने उत्तम हुन्छ है त ल त्यो आरतीको बत्ती बालेर घुमाउनु पर्छ ॐ नमो भगवते वासुदेवाय हरे नमः सुत उवाच जगृहे पौरसंरूपं भगवान्ना भगवान् भगवान्नादिभिः सम्भूतं षोडशमलादो लोकशिक्षयः यस्यां वशिषया नश्य योगनिन्नातः माभिरताम्बुजादासेद ब्रह्म विश्वसिदाम्पतिः यस्य वैवसंस्थाने कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सुतमोर्जितम् पश्यन् तदो रूपमदभ्रचक्षुषा सहस्रपादोर्भुजाननाद्भुतम् सहस्रमूर्धश्रवणाक्षिनासिकम् सहस्रमौल्यम्बरकुण्डलोल्लसत् एतन्नानवताराणाम् निधानाम् बीजमव्ययम् यस्यां सांसेन सृज्यन्ते देवतीर्यन्नरादयः स एव प्रथमम् देवम् कौमारम् सर्गमास्थितः चचार दुस्सरं ब्रह्मा ब्रह्मचर्यमखण्डितं द्वितीयं तु भवा यस्य रसातलगतां महिमा उद्धरिष्यद्मुपादत यज्ञेशौकरं वपुः तृतीयं विसर्गं च देवर्षे त्वमुपेत्यसः तन्त्रं सात्वतमाचष्ट नैष्कर्म्यं कर्मणां यत् तुल्ये धर्मकला सर्गे नरनारायणाभ्यसे भूतात्मोपशमोपेतमकरो दुस्सरं तपः पञ्चम कपिलो नाम सिद्धेश कालविप्लुतम् प्रोवाच सुरैः साङ्ख्यं तत्त्वग्रामविनिर्णयं सस्ते अत्रैरपत्यस्त्वं भीतप्राप्तो न सूयया आन्वेक्षे किमलाकार्य प्रह्लादाद्दिव्यौचिवान् ततसतमाकोत्यां रुचिर्यज्ञो व्यजायतः स्वयमाद्येशुरगणेरपास्वायम्भुवान्तरम् अष्टमे निर्देव्यां तु नाभिर्जातौरुक्रम दर्शयन् पद्मनैराणां सर्वाश्रमनमस्कृताम् ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धे मामोषधीर्विप्रांस्तेनायां स उसत्तमः रूपं स जगृहे मास्यं चाक्षुषो दधि संप्लवे नाभ्यारूप्यमयि मय्यामपाय द्वैवस्वतं मुनं मनम् सुरासुराणाम् उदतिं मन्त्रानं मन्दराचलं दन्नेकमठरूपेण कृष्ण पृष्ठ एकादशे विभो धान्वन्तरं दश मा दश समं त्रयोदश ममेव च अपाय यस्सुरारण्यन्मोहिन्या मोहयन् श्रियः चतुर्दशं नारसिंहं बिभ्रत् दैत्येन्द्रमूर्जितम् ददार करजैर्वक्षस्वे शीरकां कटकृत्यतः पञ्चदशं वामनकं कृत्वा गाद्वरं बले पदत्रयं याचमानं प्रत्यादिच्चु सृष्टिभिस्तपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहे नृपान् त्रिसप्त कृत्वा कुपीतो नीक्षत्रामकरो महिम तत सप्तदशे जात सत्यावत्यां परासात् चक्रे वेदतरो साका दृष्ट्वा पुंसोल्पमेधसः नरदेवात्मा महापन्न सुरकार्यचिकीर्षया समुद्र निग्रहादीनि चक्रे वीर्यान्यतः परम् एकोनविंशविंशति मे विष्णुषु प्राप्यजन्मनि रामकृष्णामिति भूवो भगवन् भगवान् हरद्वरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषम् बुद्धो नाम्ना जनसुतकीकेषु भविष्यति अथासो युगसन्ध्यायां दस्युप्रायेषु राजसुः जनिता विष्णु यशसो नाम्ना कल्कीर्जगत्पतिः अवतारा ह्य सङ्ख्येया हरे सत्त्वनिधेर्द्विज नियताभिदासिनः कुल्या सरसस्युसहस्रसरिषयो मनवो देव मनुपुत्र महोजस कला सर्वे हरिरेव सम्प्रजापतयस्तथा एते
संविदः अविद्या यस्मिन् कृते इति तद् ब्रह्मदर्शनम् यदेशो परता देवी माया वैशरति मति संपन्न एवेति विदुर महिम्नि स्वे महीयते एवं जन्मनि कर्माणि ह्यकर्तुर रजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पते सवा इदं विश्वमोगलीला सृजत्यवत्यक्ति न संयतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्र षड्वार्गिकं चिक्रति षड्गुणेश न चास्य कश्चिन् निपुणेन धातोरवैति जन्तुकुमनीसौति नामानि रूपाणि मनोवचो सन्तनो न कृतज्ञाभिवाम्य वाग्य सवेदधातु पदवीं परस्य दुरन्तवीर्यस्य रथाङ्गपाणि यो मायया सन्ततयानुवृत्या भजेत तत्पादसरोजगन्नम् अथे अधन्या भगवन्त इत्थम् भगवन्त इत्थम् यद्वासुदेवे किल लोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूय परिवर्त उग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तम श्लोकचरितं चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यं सस्तैनं महत् तदिदं ग्राहयामास सुतमात्मवताम्बरम् सर्ववेदी वेदेतिहासानां सारं सारं समुद्धृतं स तु संश्रवयामास महाराजं परीक्षितं प्रायो प्रविष्टं गङ्गाया परीतं परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नस्कदृशा मे स पुराणार्को धूनोदितः तत्र कीर्तयतो विप्रा विप्रशैर्भुरि तेजसः अहं चाद्य गमं तत्र निविष्टस्तदनुग्रहात् सोऽहं वः श्रावयिष्यामि यथाधीतं यथा मतिः ॐ जय जय श्रीमद्भागवते महापुराणे पारमांशायां संहितायां स्कन्दे नैमिषोपाख्याने तृतीयो श्रवहरये नमः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय श्रीबालचरणार्पणमस्तु व्यास उवाच एते ब्रुवाणं संस्तुत्य मुनीनां दीर्घसहस्रिणां वृद्धः कुलपतिः सुत बृहत्त्वत्सौनको ब्रवीत् सौनक उवाच सुत सुत महाभाग वदनो वदताम्बर कथां भागवतीं पुण्यां यदाह भगवान् शुक कस्मिन् युगे प्रवृत्तेऽयं स्थाने वा केन हेतुन कुत सञ्चरितः कृष्ण कृतवान् संहितां मुनिः तस्य पुत्रो महायोगी समदृग् निर्विकल्पकः एकान्तमते रुन्निद्रो गूढो मूढ इवेयते दृष्ट्यानुयन्त वृषिमात्मज प्रप्यमग्नं देव्यो हि या परिदधुर्न सुतस्य चित्रम् तद्वीक्ष्य पृच्छति मुनो जगतोस्तवास्ते स्त्रीपुंविदा न तु सुतस्य विवेकदृष्टे कथमालक्षित पौरे सम्प्राप्त गुरुजाङ्गलान् उत्तममूक जडवद्विचरन् गजसाभये कथं वा पाण्डवे यश राजसेर्मुनिना सह संवाद समुभोक्ता यत्र सा सत्पतिश्रुतिः स गोदो